अभिवादये अहमस्मि नारायणदत्तमिश्रः। अत्र भवतां स्वागतम् एतस्मिन् डीडी न्यूज़ वार्ता प्रसारणे। तावत् आदौ प्रमुखाः वार्ताः। केन्द्रीय वित्तमन्त्रिपदासीना निर्मला सीतारामनः अद्य सार्वजनिकक्षेत्राणाम् अधिकोषाणां कार्यजातस्य कुर्यात् समीक्षाम्। मोदी प्रशासनस्य तृतीय कार्यकालावधिकस्य प्रथम वित्त संकल्पपत्र प्रस्तुतेः पश्चात् जायेत प्रथमं समीक्षोपवेशनम्। कोलकाता दुष्कृत्य हत्या प्रकरणम् आधृत्य देशे सर्वत्र विरोधप्रदर्शनानि निरन्तरं जायमानानि। दिल्ल्याः आवासीय चिकित्सकाः अद्य स्वास्थ्यमन्त्रालयस्य सम्मुखम् अधिमार्गं निःशुल्कचिकित्सा सेवाः प्रदातुमपि विरोधार्थं सिद्धाः। हिंदू समुदायमालक्ष्य जायमानानाम् अत्याचारपरकृत्यानां विरुद्धं न्यूयॉर्क नगरे अपि प्रवासिनः बांग्लादेशीयाः विहितवन्तः मार्गीयं प्रदर्शनम्। बांग्लादेशे हिन्दुजनान् उद्दिश्य जायमान अत्याचारक्रमं प्रति वैश्विकध्यानाकर्षणमासीत् एतदुद्देश्यम्। जून मासस्य 29 दिनाङ्कात् आरब्धा अमरनाथयात्रा अद्य समाप्येत। एतस्मिन् वर्षे 5 लक्षाधिकाः भक्ताः हिममयस्य भगवतः शिवस्य विहितवन्तः सश्रद्धं दर्शनम्। अथ देशे सर्वत्र रक्षाबन्धनस्य पवित्रोत्सवः महता उत्साहेन अस्ति आचर्यमाणः। अद्यैव सम्पूर्णे हि विश्वे सगौरवं समाहात्म्यं च समाचर्यते संस्कृतदिनं। देशविदेशस्थाः संस्कृतप्रियाः संस्कृतसन्देशैः वर्धापयन्ति सर्वान्। रक्षाबन्धनपर्वणः अथ संस्कृतदिवसस्य आदौ तावत् अनेकाः साम्प्रतं वार्ताः विस्तृतीकृताः। केन्द्रीय वित्तमन्त्रिपदासीना निर्मला सीतारामनः अद्य सार्वजनिकक्षेत्रस्य अधिकोषाणां कार्यजातस्य समीक्षां कुर्यात्। मोदी प्रशासनस्य तृतीय कार्यकालावधिकायाः प्रथम वित्त संकल्पपत्र प्रस्तुतेः पश्चात् एतत् हि प्रथमं समीक्षोपवेशनं जायेत। एतस्मिन् हि समीक्षोपवेशने वित्त समावेशनपरासु विविधयोजनासु चर्चा भवति। कोलकाता नगरस्थिते राधा गोविन्दकर इत्यस्मिन् चिकित्सालये प्रशिक्षुचिकित्सिकायाः दुष्कर्मानन्तरं हत्याप्रकरणे शीर्षन्यायालयेन स्वतः संज्ञानं गृहीतम्। देशस्य मुख्यन्यायाधीशस्य DY चन्द्रचूड इत्येतस्य अध्यक्षयुतं पीठं मङ्गलवासरे तावत् एतस्मिन् प्रकरणे वादश्रवणं कर्तुमपि सिद्धम्। केन्द्रीय गृहमन्त्री अमित शाह अहमदाबाद नगरस्थे एकस्मिन् कार्यक्रमे नागरिकता संशोधनाधिनियमस्य अन्तर्गतं 88,100 जनेभ्यः भारतीय नागरिकतायाः प्रमाणपत्रं वितीर्णवान्। एतस्मिन् अवसरे असौ उक्तवान् यत् शरणार्थिनः भारतमातुः कुटुम्बे सम्मिलिताः जाताः। एषः केवलं नागरिकता प्रदानपरः कार्यक्रमावसरः नास्ति, अपितु न्यायप्रदायकः प्रकल्पः एव इति। सिर्फ देश के लाखों लोगों को, देश में बस रहे लाखों लोगों को नागरिकता देने का कार्यक्रम नहीं है। सीए देश में बस रहे लाखों शरणार्थियों को न्याय देने का और अधिकार देने का कार्यक्रम। उत्तरप्रदेशस्य परिवहन विभागेन रक्षाबन्धन पर्वणि महिलाभ्यः निःशुल्क बसयानयात्रा सौविध्यं समुद्घुष्टमस्ति। क्षेत्रीय परिवहन अधिकारी लवकुमारः संसूचितवान् यत् एतस्याः निःशुल्क यात्रा सेवायाः लाभं महिला यात्रिणः आगस्ट् मासस्य 18 दिनाङ्कस्य रात्रौ 12 वादनात् आगस्ट् मासस्य 19 दिनाङ्कस्य मध्यरात्रिं यावत् स्वीकर्तुं शक्नुवन्ति। नियमितानि लोकयानानि अतिरिच्य प्रायः 200 लोकयानानि इतोपि एतस्मिन् अवसरे सेवायां भवेयुः इत्यपि असौ संसूचितवान्। रक्षाबंधन पर्व पे हम लोग महिला यात्रियों को 18 तारीख की मध्यरात्रि से 19 तारीख की मध्यरात्रि तक निःशुल्क सेवा देंगे। जो भी महिला यात्री हमारी बसों में ट्रैवल करेंगे उनको एक 0 वैल्यू का टिकट दिया जाएगा, उनसे कोई पैसा चार्ज नहीं किया जाएगा। ये हमारी जो है माननीय मुख्यमंत्री जी के निर्देशों पे
2017 से परिवहन निगम हर रक्षाबंधन पे इस तरह की जो है हम लोग सेवाएं देते हैं। विदेश मंत्री डॉक्टर एस जयशंकरः एकदिवसीय प्रवासार्थं गतदिने कुवैत देशं प्राप्तवान्। विमानस्थले कुवैतदेशीयः विदेशमन्त्री अब्दुल्ला अली अल याहिया इत्यसौ तदीयं स्वागतं विहितवान्। अनन्तरं च जयशंकरः क्राउन् प्रिन्स् शेख सवा अल खालिद अल सबा इत्येतं सम्मिल्य राष्ट्रपति प्रधानमन्त्रिणोः पक्षतः शुभकामनाः प्रकटितवान्। असौ उक्तवान् यत् भारत कुवैत देशयोः मिथः प्राचीनः सद्भावनात्मकः मैत्रीपरः च सम्बन्धः अस्ति इति। जून मासस्य 29 दिनाङ्कात् आरब्धा अमरनाथयात्रा अद्य समाप्तिं याति। अद्य 52 दिवसीयायाः एतस्याः यात्रायाः समापनं स्यात्। सद्यः एव श्रावणपूर्णिमायाः अवसरे पवित्रगुहायां वैदिकमन्त्रोच्चारपुरस्सरं पारम्परिकपूजनम् अनुष्ठानं च समारभेत। अवधातव्यं यत् एतस्मिन् वर्षे 5 लक्षाधिकाः भक्ताः हिममयस्य भगवतः शिवस्य विहितवन्तः सश्रद्धं दर्शनम्। नवदिल्लीस्थ प्राच्यविद्या प्रतिष्ठानेन करालास्थ संस्कृतगुरुकुले संस्कृतदिवसम् उपलक्ष्य भव्यसमारोहस्य आयोजनं कृतम्। गुरुकुलस्य छात्रैः संस्कृतभाषायाः सांस्कृतिकाः च कार्यक्रमाः विहिताः। एतस्मिन् समारोहे मुख्यातिथिः संस्कृतविद्वान् डॉक्टर भास्करानन्दपाण्डेयः उक्तवान् यत् संस्कृतभाषायां जीवनाय उपयोगिनः सर्वे विषयाः सन्ति, अथ संस्कृतेन तु जीवनकला अपि साक्षात् उपदिश्यते इति। अत्र अवसरे प्रतिष्ठानस्य निदेशकः डॉक्टर जीतरामभट्टः अवदत् यत् श्रावणपूर्णिमायां रक्षाबन्धनदिने संस्कृतदिवसः आचर्यते, यतः एषः ऋषीन् प्रति कृतज्ञतायाः दिवसः अपि। पुरा ऋषितर्पणदिवसत्वेन अपि एषः दिवसः कथ्यते स्म। गुरुकुलेषु छात्राणां दीक्षादिवसः अपि एष एव संस्कृतदिवसः निगद्यते। नवदिल्लीस्थ केन्द्रीय संस्कृत विश्वविद्यालयस्य अथ दिल्लीस्थ प्रबन्धन शिक्षा शोध संस्थानस्य नाम मेरी इत्येतस्य च संयुक्तोपक्रमे संस्कृतसप्ताहपरः कलासपर्याख्यकार्यक्रमः समायोजितं गतः। छात्रेषु संस्कृतविषये जागरूकतां संवर्धयितुम् अत्र अनेकाः प्रतियोगिताः आयोजिताः, यत्र च प्रतिभाशालिनः प्रतिभागिनः पुरस्कृताः अपि जाताः। एषः संस्कृतसमाचरणपरः हि कार्यक्रमः मेरी इत्यस्य परिसरे एव अनुष्ठितः जातः। तावत् कुलपतेः प्रोफेसर वर्खेडी इत्यस्य अध्यक्षतायाम् आयोजिते संस्कृतसप्ताहस्य कार्यक्रमे युवजनानां सक्रियः सहभागितया स्पष्टमेतदभवत् यत् संस्कृतं न केवलं पारम्परिकसंस्थासु एव पाठ्यते, प्रत्युत देशस्य अन्येषु शैक्षणिकसंस्थानेषु अपि संस्कृतेन सह भारतीयसंस्कृतेः अनारतं प्रचारः जायते। तावदत्र प्रतियोगितानाम् अनेकासां भव्यम् आयोजनं दिव्या प्रस्तुतिः सर्वथा चित्ताकर्षकताम् अभजताम्। एतदतिरिच्य संस्कृतसप्ताहसमाचरणस्य एव अन्तर्गतं केन्द्रीय संस्कृत विश्वविद्यालये विद्वत्सपर्याभिधकार्यक्रमस्य अपि आयोजनं जातं, यत्र विश्वविद्यालयस्य कुलपतिना उक्तं यत् शास्त्रवैभवप्रवर्धनाय तदीयव्यापकरूपेण उपयोगः आवश्यकः, अथ च संस्कृतदिवसस्य उद्देश्यमपि एतदेव नाम निर्धार्येत यत् संस्कृतशिक्षणाय याः अपि महत्त्वपूर्णाः संस्थाः अभावादुपेक्षिताः सन्ति ताः राष्ट्रस्य मुख्ये पथे आनेतव्याः। संस्कृतदिवसस्य महत्त्वं तस्य लक्ष्यं च विशदयता प्रोफेसर शर्मणा तावदुक्तं यत् संस्कृतं न केवलं भाषा अपितु भारतीयसंस्कृतेः भारतीयज्ञानपरम्परायाः च वाहकतां भजते इति। दर्शकाः, अद्य श्रावणी पूर्णिमा अस्ति। उपाकर्मानुष्ठानमद्य विधीयते। रक्षाबन्धनपर्व अपि अद्य आचर्यते। अद्य एव च संस्कृतदिवसस्य अस्ति स्ववसरः अपि। संस्कृतदिनमाहात्म्यम् अङ्गीकृत्य सर्वत्र संस्कृतमयाः कार्यक्रमाः आयोज्यमानाः सन्ति। तावत् संस्कृते दिवसे हि अद्य स्वीय शुभकामनावचनैः सह संस्कृतमाहात्म्यं विशदयति स्वामी भद्रेशदासवर्यः। नमो नमः। संस्कृत दिवसस्य अभिनन्दनानि। संस्कृतं विज्ञानस्य भाषा, संस्कृतं कलायाः भाषा, संस्कृतं संगीतस्य भाषा, संस्कृतं आरोग्यस्य भाषा, संस्कृतं राजनीतेः भाषा, संस्कृतं ज्योतिषस्य भाषा एवं च संस्कृतं अध्यात्मविद्यायाः भाषा।
संस्कृतं पराविद्या, संस्कृतम् अपराविद्या, संस्कृतम् अध्यात्मविद्या, संस्कृतं सर्वं वर्तते। वस्तुतः संस्कृतं न केवलं भारतं यावदेव सीमितं, वस्तुतः सम्पूर्णे अपि विश्वे अनेकत्र संस्कृतस्थितिः सुविस्तीर्णा अवलोक्यते। वस्तुतः वैदेशिकाः अपि संस्कृतं प्रति श्रद्धानाः सन्तः संस्कृतदिवसावसरीयान् शुभकामनासन्देशान् सर्वत्र सारयन्तः अवलोक्यन्ते एव। तावत् पश्यन्तु तेषु एव वैदेशिकैः प्रकटितेषु शुभकामनासन्देशेषु कांश्चन अंकितान् सन्देशविशेषान्। नमो नमः। मम नाम हर्षः, केनडादेशे वसामि। विश्वसंस्कृतदिनस्य सर्वेभ्यः शुभाशयाः। जयतु संस्कृतं, जयतु भारतम्। नमस्कार, नमस्तुभ्यम्। अत्र स्वीडन् देशे यूरोपस्य उत्तरदिशि संस्कृतस्य मित्राणि अपि सन्ति। दुर्भाग्येन बहु न, परन्तु 1838तमे वर्षस्य ऐतिहासिकस्य शिलालेखः अपि अस्ति, यः उपसाला विश्वविद्यालयस्य प्रथमेन संस्कृतस्य शिक्षकेन ओटो तुल्बेर्ये इत्यनेन उत्कीर्णः अस्ति इति मनसि कृत्वा यूरोपस्य उत्तरतः संस्कृतदिवसस्य शुभकामना। प्रियाः दर्शकाः, संस्कृतदिवसीये अद्यतने द्विप्रहरपरे 2 भवन्तः समये अपि संस्कृतानुरागिणः विशिष्टम् अर्धहोरावधिकं संस्कृतमयं हि वन्दे संस्कृतम् इत्याख्यकार्यक्रमं द्रष्टुं शक्नुवन्ति। तावत् पश्यन्तु सक्रमम् अस्मदीयशुभकामनासन्देशं, ततः च संस्कृतदिवसीयकार्यक्रमस्य प्रचारपरं चलच्चित्रमपि। ज्ञान विज्ञान समस्त विधानानां भाषा संस्कृतम्। संस्कृति संस्कारयोः परिचितिः संस्कृतम्। भारत भारतीयतयोः सम्पूर्णाभिज्ञान भाषा संस्कृतम्। पश्यन्तु, शृण्वन्तु, पठन्तु च संस्कृतभाषां। स्वीकुर्वन्तु नः शुभकामनाः संस्कृतदिवसावसरे। भाति भारतमिदं भासितं च संस्कृतम्। वन्दे भारतं, वन्दे भारत भारतीयता परिभाषकं च संस्कृतम्। सकल प्राण प्रचोदकम्। आगच्छन्तु आगच्छन्तु क्षेत्रं पश्यन्तु। संस्कृत दिवस के अवसर पर देखिए विशेष कार्यक्रम वंदे संस्कृतम, आज दोपहर 2 बजे डीडी न्यूज पर। एतेन सहैव एतत् वार्ता संस्करणम् अधुना सम्पद्यते। अभिनववार्ताभिः सह पुनः उपस्थास्यामः। तावत् मङ्गलं भूयात्।